ಹುಡುಗರು मतदानम् अस्ति कृपया भवती निश्चयेन मतदानं कुर्वन्तु। मतदानं करोमि चेत् तदर्थं मतदानं न करोमि तथा न वदतु भगिनी। मतदानम् अस्माकं कर्तव्यम् अस्ति। भवती मतदानं कर्तव्यमेव। अतः कृपया सप्तमदिनाङ्के मे मासे सप्तमदिनाङ्के मतदानं करोतु। अहं करोमि, निश्चयेन करोमि। अस्तु, आगच्छन्तु आगच्छन्तु मतदानं कुर्वन्तु। आगच्छन्तु आगच्छन्तु मतदानं कुर्मः। गिरिजा भगिनी, नागवेणी भगिनी मे मासे सप्तमदिनाङ्के मतदानं करोमि इति उक्तवती। भवती अपि निश्चयेन मतदानं करोति किल? किमर्थं मतदानं भगिनी? तथा किमर्थमिति न वदतु भगिनी। मतदानम् अस्माकं कर्तव्यम् अस्ति। देशस्य रक्षणं करणीयम्। अतः भवती निश्चयेन मतदानं करोतु। अस्तु भगिनी। आगच्छन्तु आगच्छन्तु मतदानं कुर्मः। आगच्छन्तु आगच्छन्तु मतदानं कुर्मः। आगच्छन्तु आगच्छन्तु सर्वे आगच्छन्तु। व्यक्तिं दृष्ट्वा मतदानं करोतु। कृपया भवती मतदानं करोति किल? अस्तु, धन्यवादः। आगच्छन्तु आगच्छन्तु मतदानं कुर्मः। अहम् अन्नदानं रक्तदानं करोमि, मतदानं न करोमि। भगिनी शृणोतु, सम्यक् शृणोतु। भवती अन्नदानं करोति चेत् दरिद्राणाम् उदरं पूर्णं भवति। भवती रक्तदानं करोति चेत् सर्वे जनानां कृते जीवनं भवति। भवती मतदानं करोति चेत् देशस्य प्रजाप्रभुत्वस्य जीवनम्। अस्तु, अहं मतदानं करोमि। आगच्छन्तु आगच्छन्तु मतदानं कुर्वन्तु। आगच्छन्तु ಬರ್ರಿ। ಕುರುವಂತು ಕುರುವಂತು मतदानं कुर्वन्तु। भवती मतदानं करोति किल? भवती कस्य कृते मतदानं करोमि इति पृच्छति किल? यः देशस्य रक्षणं करोति, यः उत्तम व्यक्तिः अस्ति, यः अस्माकं समस्यान् शृणोति, तेषां कृते भवती सम्यक् मतदानं करोतु। प्रजाप्रभुत्वं ते रक्षयन्ति किल? तेषां कृते भवती मतदानं